श्रीमद् वाल्मीकि रामायणं सुंदरकांडं प्रथमः सर्गः। सीताम् अन्वेष्टुं लंकां जिगमिषुर् हनुमान् महेन्द्रशिखरात् उत्प्लुत्य जलम् अद्यातुर्गत्य स्वशिखरे विश्राममर्थयमानं मैनाकं करतलसंस्पर्शनेन सम्मान्य स्वबलपरीक्षाय वरदानपूर्वकं देवैः प्रेषितां निच्छरीरूपधारिणीं सुरसामुखं व्याधाय परिपालयन्तीं धृत सूक्ष्मरूपस्तदुदरं प्रविश्यापि अहिंसित्वैव बहिर्निरागच्छत्। तथैव सिंहिकाख्य निच्छरीं मुखं व्याधाय ग्रसितुं प्रतिपालयन्तीं स्वीकृत सूक्ष्मदेह तदुदरं प्रविश्य विदारणपूर्वकं व्यापातपत्। अत च राक्षस जन संभ्रमं वारयिष्यन् निजदेहं तनूकृत्य लंका बहिस्थलं बहिर्भगिरिशिखरे न्यपतत्। ततो रावणनीताया सीताया शत्रुकर्षणः इयेष पदमन्वेष्टुं चारणाचरिते पथि दुष्करं निष्प्रति द्वन्द्वं चिकीर्षन् कर्म वानरः सुमुदग्रशिरो ग्रीवो गवां प्रतिरिवा बभौ। अत वै दूर्यवर्णेषु शाद्वलेषु महाबलः धीरसलिलकल्पेषु विचचार यथा सुखं द्विजान् वित्रासमसयन् धीमान् उरसा पादपान् हरन् मृगाश्च सुमहून् सुबहून् निघ्नन् प्रवृद्धैव केसरी नीललोहितमाजिष्टं माजिष्ठ पद्मवर्णैः सितासितैः स्वभावसिद्धैर्विमलैः धातुभिः समलङ्कृतं कामरूपिभिराविष्टम् अभीक्ष्णं सपरिच्छदैः यक्षकिन्नरगन्धर्वैर्देवकल्पैः सपन्नगैः सतस्य गिरिवर्यस्य तलेनागवरायुते तिष्ठन् कपिवरस्तत्र ह्रदे नागैवाक् इवा बभौ। सूर्याय महेन्द्राय पवनाय स्वयंभुवे भूतेभ्यश्चाञ्जलिं कृत्वा चकारगमने मतिम् अञ्जलिं प्राङ्मुखं कुर्वन् पवनायात्मयोनये ततो हि ववृधे गन्तुं दक्षिणो दक्षिणम् दक्षिणां दिशं प्लवग प्रवरैर्दृष्टः प्लवने कृतनिश्चयः ववृदे रामवृद्ध्यर्थं समुद्र इव पर्वसु निष्प्रमाणः शरीरः सालिलङ्घयिषुर अर्णवं बाहुभ्यां पीडयामास चरणाभ्यां च पर्वतं सचचाला चलश्चाशु मुहूर्तं कपिपीडितः तरूणां पुष्पिताग्राणां सर्वं पुष्पमशातयत्। तेन पादपमुक्तेन पुष्पैघेन सुगन्धिना सर्वतः सवृतशैलो बभौ पुष्पमयो यथा तेन चोत्तमवीर्येण पीड्यमानस्य पर्वतः सलिलं सम्प्रसुस्राव मदमत्त इव द्विपः पीड्यमानस्तु बलिना महेन्द्रस्तेन पर्वतः रीतिर्निवर्तयामास निवर्तयामास काञ्चनाञ्जनराजतीः। मुमोच च शिला शैलो विशाला समनशिलाः मध्यमेनार्चिषा जुष्टो धूमराजीरिवानलः हरिणा पीड्यमानेन पीड्यमानानि सर्वतः
गुहाविष्टानि सत्वानि विने दुर्विकृतैः स्वरैः समहान् सत्वव सन्नादः शैलपीडानिमित्तजः पृथिवीं पूरयामास दिशश्चेपवनानि च शिरोभिः पृथुभिर्नागा व्यक्तस्वस्तित कलत्तनैः वमन्तः पावकं घोरं ददंशूर्दशनैः शिलाः तास्तदा सविषैर्दष्टाः कुपितैस्तैर्महाशिलाः जज्वलुः पावको दीप्ता विबिधुषमः सहस्रधा यानि त्वौषधजालानि यानि त्वौषधजालानि तस्मिन् जातानि पर्वते विषघ्नान्यपि नागानां न शोकु शमितुं विषम् विद्यते यं गिरिर्भूतैरिति मत्वा तपस्विनः त्रस्ता विद्याधरास्तस्मात् उत्पेतु स्त्रीगणैः सह पानभूमिगतं हित्वा हैममासनभाजनं पात्राणि च महार्हाणि करकांशहिरण्मयान् लेह्यानुच्चाववा चावचान् भक्ष्यान् मांसानि विविधानि च आशभानि च चर्माणि खड्गाश्च कनकत्स्वरून् कृतकण्ठगुणाः क्षीबा रक्तमाल्यानुलेपनाः रक्ताक्षाः पुष्कराक्षाश्च गगनं प्रतिपेदिरे हारनूपुरकेयूरपारिहार्यधरा स्त्रियः विस्मिता सस्मितास्तस्तुराकाशे रमणैः सह दर्शयन्तो महाविद्यां विद्याधरमहर्षयः सहितास्तस्तु तुराकाशे वीक्षां चक्रुश्च पर्वतं शुश्रुवुश्च तदा शब्दं ऋषीणां भावितात्मनां चारणानां च सिद्धानां स्थितानां विमलेम्बरे एष पर्वतसङ्काशो हनुमान् मारुतात्मजः तितीर्षति महावेगः समुद्रं वरुणालयं रामार्थं वानरार्थं च चिकीर्षन् कर्म दुष्करं समुद्रस्य परं पारं दुष्प्रापं प्राप्तुमिच्छति इति विद्याधरा वाचः श्रुत्वा तेषां तपस्विनां तमप्रमेयं ददृशुः पर्वते वानरर्षभं दधुवे च स रोमाणि चकम्पे चानलोपमः ननाद च महानादं सुमहानिवरोतो यदः आनुपूर्व्या च वृत्तं तल्लाङ्गूलं लोमभिश्चितम् उत्पतिष्यन् विचिक्षेप पक्षिराजैवोरगं तस्य लाङ्गूलमाविद्धम् अतिवेगस्य पृष्ठतः ददृशे गरुडेनेव ह्रियमाणो महोरगः बाहु संतम्बमायामास महापरिग सन्निभौ आभसादकपि कट्यां चरणौ संचुकोचः च संहृत्य च भुजौ श्रीमान् तथैव च शिरोधरां तेजसत्वं तथा वीर्यम् अविवेश सह वीर्यवान् मार्गमालोकयन् दूरात् ऊर्ध्वप्राणिहिते क्षणः रुरोध हृदये प्राणानाकाशमवलोकयन् पद्भ्यां दृढमवस्थानां कृत्वा स कपि कुञ्जरः निकुच्य कर्णौ हनुमान् उत्पतिष्यन् महाबलः वानरान् वानरश्रेष्ठ इदं वचनमब्रवीत् यदा राघव निर्मुक्तः शरः श्वसन विक्रमः गच्छेत् गमिष्यामि
लंकां रावणपालितां नहि द्रक्ष्यामि यदि तां लंकायां जनकात्मजाम् अनेनैव हि वेगेन गमिष्यामि सुरालयं यदि वा त्रिदिवे सीतां न द्रक्ष्यामि कृतश्रमः भद्वा राक्षसराजानाम् आनयिष्यामि रावणं सर्वथा कृतकार्योऽहम् एष्यामि सह सीतया आनयिष्यामि वा लंकां समुत्पाट्य स रावणाम् एवमुक्त्वा तु हनुमान् वानरो वानरोत्तमः उत्पपातात् वेगेन वेगवान् अविचारयन् सुपर्णमिव चात्मानं मेने च कपिकुञ्जरः समुत्पतति वेगात्तु वेगात्ते नर नगग्रोहिणः संहृत्य निटपान् सर्वान् विटपान् सर्वान् समुत्पेतुः समन्ततः समत्तको यष्टिभकान् पादपान् पुष्पशालिनः उद्बहुन् उरुवेगेन जगाम विमलेम्बरे ऊरुवेगोत्थिता वृक्षा मुहूर्तं कपि मन्वतुः मन्वयुः प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः तमूरुवेगोन्मतिताः सालाशान्ये न गौतमाः अनुजग्मुर्हनुमन्तं सैन्या इव महीपतिं सुपुष्पिताग्रैर्बहुभिः पादपैरन्वितः कपिः हनुमान् पर्वताकारे बभूवाद्भुतदर्शनः सारवन्तोत ये वृक्षा न्यमञ्जल्लवनाम्बसि भयादिव महेन्द्रस्य पर्वतावरुणालये सनानाकुसुमैः कीर्णः कपिः साङ्कुरकोरकैः शुशुभे मेघसङ्काशः स्वद्योतैरिव पर्वतः विमुक्तास्तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः व्यवशीर्यन्त सलिले निवृत्ता सुहृदो यथा लघुत्वेनोपपन्नं तद्विचित्रं सागरे पतत् द्रुमाणां विविधं पुष्पं कपिवायुसमीरितम् ताराचितामिवाकाशं प्रभौ स महानवः पुष्पैगेन सुरान् सुगन्धेन नानावर्णेन वानरः बभौ मेघ इवोद्यन्वै विद्युत् गण विभूषितः तस्य वेगसमुद्भूतैः पुष्पैस्तोयमदृश्यत ताराभिरिव रामाभिर् उदिताभिर्वाम्बरं तस्माम्बरगतौ बाहु ददृशाते प्रसारितौ पर्वताग्राद्विनिष्क्रान्तौ पञ्चास्याविव पन्नगौ पिबन्निव बभौ चापि सोर्मिजालं महार्णवं पिपासुरिव चाकाशं ददृशे स महाकपिः तस्य विद्युत्प्रभाकारे वायुमार्गानुसारिणः नयने विप्रकाशेते पर्वतस्थाविमानलौ पिङ्के पिङ्गाक्षमुख्यस्य बृहति परिमण्डले चक्षुषी सम्प्रकाशेते चन्द्रसूर्याविवस्थितौ सुखं मुखं नासिकया तस्य ताम्रभौ सन्ध्यया समभिस्पृष्टं यथा स्यात् सूर्यमण्डलं लाङ्गूलं च समाविद्धं प्लवमानस्य शोभते अम्बरे वायुपुत्रस्य शक्रध्वज इवोच्छ्रितम् लाङ्गूलचक्रो हनुमान् शुक्लदं श्रोणिलात्मजः व्यरोचत महाप्राज्ञः परिवेशीव भास्करः स्फिग्देशेनातिक्नाताम्रेण रराजसः महाकपिः महता दारितेन्देव गिरि
गैरिक धातूनां तस्य वानरसिंहस्य प्लवमानस्य सागरं कक्षान्तरगतो वायु जीमूत इव गर्जति खेयता निपतत्युल्का उत्तरान्ताद्विनिस्पृता दृश्यते सानुबन्धा च तथा स कपि कुञ्जरः पतत्पदङ्गसङ्काशो व्यायथ शुशुभे कपिः प्रवृद्ध इव मातङ्गः कक्षया बध्यमानया उपरिष्टाच्छरीरेण छायया छावरा छावगाढया सागरे मारुताविष्टा नौरिवासी तथा कपि कपिः यम यम देश समुद्रस्य जगाम स महाकपिः सतु तस्यांगवेगेन सोर्मादैव लक्ष्यते सागरस्योर्मिजालानां मूरसा शैलवश्मना अभिघ्नंस्तु महावेगः पुप्लुवे स महाकपिः कपिवातश्च बलवान् मेघवातश्च निर्गतः सागरं भीम निर्ग्रातम् कम्पयामास तुर्भृशं विकर्षन् नूर्मिजालानि बृहन्ती लवनाम्बसि पुप्लुवे कपिशार्दूलो विकिरान्निव विकिरन्निव रोदसी मेष्पन्दरसङ्काशान् उद्गतान् सुमहार्णवे अत्यक्रामन्महावेगस्तरङ्गान् गणयन्निव तस्य वेगसमुद्र द्रुतं समुद्दुष्टं जलं सजलदं तदा अम्बरस्थं विबभ्राजे शरद्भ्रमित्वा ततं तिमिनलजशाः कूर्मा दृश्यन्ते विव्रतास्तदा वस्त्रापकर्षणेनैव शरीराणि शरीरिणां क्रममानां समीक्ष्यात भुजगा सागरङ्गमाः व्योम्नितं कपिशार्दूलं सुपर्णमिव मेनिरे दशयोजनविस्तीर्णा त्रिंशद्योजनमायया मायता छाया वानरसिंहस्य जवे चारुतराभवत् श्वेताभ्रगणराजीव वायुपुत्रानुगामिनी तस्य सा शुशुभे छाया पतिता लवनाम्बसि शुशुभे स महातेजा महाकार्यो महाकपिः वायुमार्गे निरालम्बे पक्षवानिव पर्वतः येनासौ याति बलवान् वेगेन कपिकुञ्जरः तेन मार्गेण सहसा द्रोणीकृत इवार्णवः आपाते पक्षिसङ्गानां पक्षिराजैव व्रजन् हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा पाण्डुरारुणवर्णानि नीलमञ्जिष्टकानि च कपिना कृत्यमानानि महाभ्राणि च काशिरे प्रविशान्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव दृश्यते प्लवमानं तु तं दृष्ट्वा प्लवगं त्वरितं तदा वावृषुस्तत्र पुष्पाणि देवगन्धर्वदानवाः ततापनहितं सूर्यः प्लवन्तं वानरेश्वरं शेषे वेच तदा वायु रामकार्यार्थ सिद्धये ऋषयस्तुष्टुवश्चैनं प्लवमानं विहाय सा जगुश्च देवगन्धर्वाः प्रशंसन्तो वनौकसं नागाशतुष्टुवुर्यक्षा रक्षांसि विविधानि च प्रेक्ष्य सर्वे कपिवरं सहसा विगत
विगतक्लमम् तस्मिन् प्लवगशादूले प्लवमाने हनुमति इक्ष्वाकुकुलमानार्ति चिन्तयामास महासागरः साहाय्यं वानरेन्द्रस्य यदिनाहं हनुमतः करिष्यामि भविष्यामि सर्ववाचो विवक्षताम् अहमिक्ष्वाकुनादेनातेन सागरेण विवर्धितः इक्ष्वाकुसचिवश्चायं तन्नार्हत्यमवसादितुं तथा मया विधातव्यं विश्रमेत यथा कपिः शेषं च मयि विश्रान्तः सुखी सोऽति तरिष्यति इति कृत्वा मतिं साध्वीं समुद्रत समुद्रश्छन्नमन्वसि हिरण्यानाभं मैनाकं उवाच गिरिसत्तमं त्वमिहासुरसङ्गानां देवराज्ञा महात्मना पातलनि पातालनिलयानां हि परिगः सन्निवेशितः त्वमेषां ज्ञातवीर्याणां पुनरेवोत्पत्ति पतिष्यतां पातालस्य प्रमेयस्य द्वारमावृत्य तिष्ठसि तिर्यगूर्ध्व मदश्चैव शक्तिस्ते शैलवर्धितुं तस्मात् संचोदयामि त्वामुत्तिष्ठ गिरिसत्तमं स एष कपिशार्दूलस्त्वामुत् त्वामुपर्योति वीर्यवान् हनुमान् रामकार्यार्थी भीमकर्मा कमाप्लुतः स्वमाप्लुतः अस्य साह्यं मया कार्यम् इक्ष्वाकुकुलवर्तिनः मम इक्ष्वाकवः पूज्याः परं पूज्य तमास्तव कुरु साचिव्यमस्माकं ननः कार्यमतिक्रमेत् कर्तव्यमकृतं कार्यं सतां मन्युमुदीरयेत् सलिला दूर्ध्व मुत्तिष्ठ अतिष्ठत्वेष कपिस्त्वयि अस्माकमतिथि अतिथिश्चैव पूज्यश्च प्लवतां वर चामीकर महानाभ देवगन्धर्वसेवित हनुमान् स्त्वयि विश्रान्तस्ततशेषं गमिष्यति काकुस्तस्या नृशंस्यं च मैथिल्याश्च विवासनं श्रमं च प्लवगेन्द्रस्य समीक्षोद्दातुमर्हसि हिरण्यगर्भो मैनाको निशम्य लवनाम्बसः उत्पपातजलातूर्णं महाद्रुमलतावृतः न स सागरजलं भित्वा बभूवात्यच्छ्रितस्तदा यथा जलधरं भित्वा दीप्तरश्मिर्दिवाकरः स महात्मा मुहूर्तेन पर्वतसलिलावृतः दर्शयामास शृङ्गाणि सागरेण नियोज शातकुम्भमयैः शृङ्गैः सङ्किन्नरमहोरगैः आदित्योदय सङ्काशै उल्लिखितभिः इवाम्बरं तस्य जाम्बूनदैः शृङ्गैः पर्वतस्य समुत्थितैः आकाशं शस्त्रसङ्काशम् अभवत् काञ्चनप्रभं जातरूपमयैः शृङ्गैर्व्राजमानैर्महाप्रभैः आदित्यशतसङ्काशः सोऽभवद्गिरिसत्तमः समुत्थितम् असङ्गेन हनुमानग्रतस्थितं मध्ये लवनतो यस्य विघ्नोऽयमिति निश्चितः सतमुच्छ्रित मत्यर्थं महावेगो महाकपिः उरसा पातयामास जीमूतमिव मारुतः सतदा साधितस्तेन कपिना पर्वतोत्तमः
बुद्धा बुद्ध्वा तस्य झरेर्वेगम जगर्षे च ननाद च तमाकाशगतं वीरम् आकाशे समुपस्थितः प्रीतो हृष्टमना वाक्यम् अब्रवीत् पर्वतः कपिम् मानुषं धारयन् रूपम् आत्मनशिखरे स्थितः दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तम निपद्य मम शृङ्गेषु सुखं विश्राम्य विश्रम्य गम्यतां राघवस्य कुले जातै उदधिः परिवर्धितः सत्त्वां रामहिते युक्तं प्रत्यचर्यति प्रत्यर्चयति सागरः कृतेन कृते च प्रतिकर्तव्यं एष धर्मः सनातनः सोऽयं तत्प्रतिकारार्थीं त्वत्तः सम्मानमर्हति त्वन्निमित्तमनेनाहं बहुमानात् प्रवोदितः प्रचोदितः त्वन्निमित्तमनेनाहं बहुमानात् प्रचोदितः योजनानां शतं चापि कपिरेश स्वमातुल स्वमाप्लुतः तव सानुषु विश्रान्तः शेषं प्रकमतामिति प्रकमतामिति तिष्ठत्वं शरीशार्दूल हरिशार्दूल मयि विश्रम्य गम्यताम् तदितं गन्धवत्स्वादु गन्धमूलफलं बहु तदास्वाद्य हरिश्रेष्ठ निःश्रान्तोत गमिष्यसि अस्माकमपि सम्बन्धः कपिमुख्य त्वयास्ति वै प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः वेगवन्तः प्लवन्तो ये प्लवगा मारुतात्मज तेषां मुख्यतमं मन्ये त्वामहं कपिकुञ्जर अतिथिः किल पूजार्हः प्राकृतोऽपि विजानता धर्मं जिज्ञासमानेन किं पुनर्यादृशो भवान् त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जर पूजिते त्वयि धर्मज्ञे पूजां प्राप्नोति मारुतः तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणं पूर्वं कृतयुगे तात पूर्वता पक्षिणो भवन् तेऽपि जग्मुर्दिशः सर्वा गरुडा इव वेगिनः ततस्तेषु प्रयातेषु देवसङ्गाः सहर्षिभिः भूतानि च भयं जग्मुस्तेषां पतनशङ्कयां ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः पक्षां शिच्छेद वज्रेण ततः शतसहस्रशः उपगत क्रुद्धो वज्रमुद्यम्य देवराट् ततोऽहं सहसा क्षिप्तः श्वसनेन महात्मना अस्मिन् लवनतो ये च प्रक्षिप्तः प्लवगौतम गुप्तपक्षः समग्रश्च तव पित्राभिरक्षितः ततोऽहं मानयामि त्वां मान्योऽसि मम मारुते त्वया ममैष सम्बन्धः कपिमुख्यमहागुणः अस्मिन्नेवङ्गते कार्ये सागरस्य ममैव च प्रीतिं प्रीतमनाः कर्तुं त्वमर्हसि महामते श्रमं मोक्षय पूजां च गृहाणत हरिसत्तम प्रीतिं च मम मान्यस्य प्रीतोऽस्मि तव दर्शनात् एवमुक्तः कपिश्रेष्ठस्तं न गौतमम् अब्रवीत् प्रीतोऽस्मि कृतमातिथ्यं मन्युरोषोपनीयतां स्वस्ते कार्यकालो मे अहश्चाप्यति वर्तते प्रतिज्ञा च मया दत्ता न स्थातव्यमिहं इहान्तरा इत्युक्त्वा पाणिना शैलम् आलभ्य हरिपुङ्गवः जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव स पर्वतसमुद्राभ्यां बहुमानादवेक्षितः पूजितश्चोपपन्नाभिर्
आशीर्भिर बिनस बिनंदितः अथोध्वं दूरमागत्य हित्वा शैल महार्णवे महार्णवो पितुः पन्तानमासाद्य जगाम विमलेम्बरे भूयश्च चोध्वं गतिं प्राप्य गिरिं गिरिं तमवलोकयन् वायुसूनुर्निरालम्बो जगाम कपिकुञ्जरः तद्वितीयं हनुमतो दृष्ट्वा कर्म सुदुष्करं प्रशशंसुसुरा सर्वे सिद्धाश्च परमश्रयः देवताश्चाभवन् हृष्टा तत्रस्तस्य कर्मणा काञ्चनस्य सुनाभस्य असहस्राक्षस्य वासवः उवाच वचनं धीमान् परितोषात् स गद्गदम् सुनाभं पर्वतश्रेष्ठं स्वयमेव शचीपतिः हिरण्यनाभः शैलेन्द्र परितुष्टोऽस्मि ते भृशम् अभयं ते प्रयच्छामि गच्छ सौम्य यथा सुखम् साह्यं कृतं ते सुमहद्भिः श्रान्तस्य हनुमतः क्रमतो योजन शतं निर्भयस्य भये सति रामस्यैष हितायैव याति दाशरथेः कपिः सत्क्रियां कुर्वता शक्त्या तोषितोऽस्मि दृढं त्वया स अलभत् विपुलं पर्वतोत्तमः देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुं स वै दत्तवरः शैला शैलो बभूवावस्थितस्तदा हनुमांश मुहूर्तेन व्यतिचक्रामसागरं ततो देवास गन्धर्वाः सिद्धाश्च परमश्रयः अब्रुवन् सूर्यसङ्काशां सुरसां नागमातरम् अयं वातात्मज श्रीमान् प्लवते सागरोपरि हनुमान् नाम तस्य त्वं मुहूर्तं विघ्नमाचर राक्षसं रूपमास्थाय सुघोरं पर्वतोपमं दंश्राकरालं पिङ्गाक्षं वक्त्रं कृत्वा नभस्पृशं बलमिच्छामहे ज्ञातुं भूयश्चास्य पराक्रमं त्वां वेजिष्यत् युपानेन विषादं वा गमिष्यति एवमुक्ता तु सा देवी दैवतैरभि सत्कृता समुद्रमध्ये सुरसा बिभ्रति राक्षसं वपुः विकृतं च विरूपं च सर्वस्य च भयावहं लवमानं हनुमन्तम् आवृत्येदम् उवाच च उवाचः मम भक्ष्य प्रतिष्ठस्त त्वम् ईश्वरैर्वानरर्षभः अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननं वरयेष पुरा दत्तो मम छात्रोति सत्वरां व्यादाय वक्त्रं विपुलं स्थिता सा मालतेः पुरः एवमुक्तसुरसया प्रहृष्टवदनो ब्रवीत् रामो दाशरथिर्नाम प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्रात्रा वैदेह्या चापि भार्यया अस्य कार्यविषक्तस्य बद्धवैरस्य राक्षसैः तस्य सीता हृता भार्या रावणेन यशस्विनी तस्या सकाशं दूतोऽहं गमिष्ये रामशासनात् कर्तुमर्हसि राम साह्यं विषयवासिनी अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोति मे एवमुक्ता हनुमता सुरसा कामरूपिणी अब्रवीन्नातिवर्तेन्मां कश्चिदेशवरो मम तं प्रयान्तं समुद्वीक्ष्य सुरसा वाक्यमब्रवीत् बलं जिज्ञासमाना सा नागमाता हनुमतः निविश्य वदनं मेद्य गन्तव्यं वानरोत्तम वरयेष पुरा दत्तो मम छात्रोति सत्वरां व्यादाय विपुलं वक्त्रं स्थिता सा मारुतेः पुरः एवमुक्ता सुरसया क्रुद्धो वानरपुङ्गवः
अब्रवीत कुरु वै वक्त्रं येन मां विषहिष्यसि इत्युक्त्वा सुरसां क्रुद्धो दशयोजनमायतां दशयोजनविस्तारो हनुमान् अभवत् तदा तं दृष्ट्वा मेघसङ्काशं दशयोजनमायतं चकार सुरसाभ्यास्यं विंशद्योजनमायतम् हनुमान् सुततः क्रुद्धः त्रिंशत्योजनमायतः चकार सुरसा वक्त्रं चत्वारिंशत्तोच्छ्रितं बभूव हनुमान् वीरः पञ्चशद्योजनोच्छ्रितः चकार सुरसा वक्त्रं षष्टिं योजनमुच्छ्रितं तदैव हनुमान् वीरः सप्ततिं योजनोच्छ्रितः चकार सुरसा वक्त्रम् अशीतं योजनोच्छ्रितं हनुमान् नलप्रख्यो नवतिं योजनोच्छ्रितः चकार सुरसा वक्त्रं शतयोजनमायतं तद्दृष्ट्वा व्यादितं स्वास्यं वायुपुत्र स बुद्धिमान् दीर्घजिह्वं सुरसया सुभीमं नरकोपमं संक्षिप्तया संक्षिप्त्यात्मनः कायं जीमूत इव मारुतिः तस्मिन् मुहूर्ते हनुमान् बभूवाङ्गुष्टमात्रकः सोऽभिपद्यात तद्वक्त्रं निष्पत्य च महाबलः अन्तरिक्षे स्थितः श्रीमान् इदं वचनमब्रवीत् प्रविष्टोऽस्मि हि ते वक्त्रं दाक्षायणि दाक्षायणि नमोऽस्तु ते गमिष्ये यत्र वै देहि सत्यश्चासीत् वरस्तवं तं दृष्ट्वा वदनान्मुक्तं चन्द्रं राहुमुखादिवम् अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् अर्थसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यथा सुखं समानय च वैदेहीं राघवेण महात्मना तत्तृतीयं हनुमतो दृष्ट्वा कर्म सुदुष्करं साधु साधिति भूतानि प्रशंसुस्तदाकारिं ससागरमना दृश्यम् अभ्येत्य वरुणालयं जगामाकाश माविश्य वेगेन गरुडोपमः सेविते वारिधाराभिः पतगैश्च निषेविते चरिते कौशिकाचार्यै रावतन तनि सेविते सिंहकुञ्जरद शार्दूल पतगोरन पतगोरगवाहनैः विमानैः सम्पतश्च विमलैः समलं कृते वज्राशनि समत्पर्शैः पावकौरिव शोभिते कृतपुण्यैर्महाभागौ भागैः स्वर्गजितभिरादिष्ठते वहता हव्यमत्यन्तं सेविते चित्रभानुना ग्रहनक्षत्रचन्द्रार्क तारागणविभूषिते महर्षि गणगन्धर्व वनागयक्ष समाकुले विविक्ते विमले विश्वे विश्वावसुनि सेविते महर्षि गणगन्धर्वान् गन्धर्व नागयक्ष समाकुले विवेके विमले विश्वे विश्वावसुनि सुनिषेविते देवराज गजाक्रांत चंद्र सूर्य सूर्यपते शिवे वितानि जीवलोकस्य विमले ब्रह्म निर्मिते बहुशः सेविते वीरैः विद्याधर गणैर्वृतः जगाम वायुमार्गे च मारुत्मानिव मारुतिः हनुमान् मेघजालानि प्राकर्षन् मारुते मारुतो यथा काला गुरुसवर्णानि रक्तपीतासितानि च कपिना कृष्यमाणानि महाभ्राणि च काशिरे प्रविशन्
नभ्रजालानि निष्पतंश पुनः पुनः प्रावृषीन् दुरिवाभाति निष्पतन् प्रविशंस्तथा प्रदृश्यमानः सर्वत्र हनुमान् मारुतात्मजः भेजे वरं निरालम्बम् पक्षयुक्त इवाद्विराट् प्लवमानं तु तं दृष्ट्वा सिंहिका नाम राक्षसी मम सा चिन्तयामास प्रवृद्धा कामरूपिणी अद्य दीर्घस्य कालस्य भविष्याहमाशिता इदं मम महासत्त्वं चिरस्य वशमागतम् इति सञ्चिन्त्य मनसा छायामस्य समाक्षिप छायायां गृह्यमानायां चिन्तयामास वानरः समाक्षिप्तोऽस्मि सहसा षड्गुहकृत पराक्रमः प्रतिलोभेन वातेन महानौरिव सागरे तिर्यगूर्ध्वमदश्चैव वीक्षमानस्तदा कपिः ददर्श स महासत्त्वम् उत्थितं लक्ष्मणाम्बसि लवणाम्बसि तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृताननां कपिराज्ञायता व्याख्यातं सत्त्वमद् अद्भुतदर्शनं छायाग्राही महावीर्यं तदिदं नात्र संशयः सतां बद्धार्थतत्त्वेन सिंहिकां मतिमान् कपिः व्यवर्धत महाकायः प्रावृषीव बलाहकः तस्य सा काममुद्वीक्ष्य वर्धमानं महाकपेः वक्त्रं प्रासारयामास पातालाम्बरसन्निभं घनराजीवद्गर्जन्ति वानरं समभिद्रवं सददर्श ततस्तस्य विकृतं सुमहन् मुखम् कायमात्रं च मेधावी मर्माणि च महाकपिः सतस्या विकृते वक्त्रे वज्रं संहननः कपिः संक्षिप्य मुहुरात्मानं निपपात महाकपिः आस्ये तस्या निमञ्जन्तं ददृशु सिद्धचारणाः यस्य मानं यथा चन्द्रं पूर्णं पर्वणि राहुणां ततस्तस्या नखैस्ति मर्माण्युत्कृत्य वानरः उत्पपातात् वेगेन मनसंपात विक्रमः तां तु दिष्ट्या च धृत्या च दाक्षिण्येन निपात्य सः कपि प्रवीरो वेगेन ववृदे पुनरात्मवान् हृतहृत्सा हनुमता पपात विदुराम्भसि स्वयं भुवैव हनुमान् सृष्टस्तस्या निपातने तां हतां वानरेणाशु पतितां वीक्ष्य संहिकां भूतान्याकाशचारिणी ततूचुः प्लवगौतमं भीममद्य कृतं कर्म महत्सत्त्वं त्वया हतं साधयार्थमभिप्रेय प्रेतम् अरिष्टं प्लवतां वर यस्य ते तानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्वीक्ष दाक्ष्य सकर्मसु नरसीदति सतैः सम्पूजित पूज्यं प्रतिपन् न प्रयोजनैः जगामाकाशमाविक्य माविश्य पन्नगान् शनवत् कपिः प्राप्तभूयिष्ट पारस्तु सर्वतः परिलोकयन् योजनानां शतस्यान्ते वनराज्ञीं ददर्श च सः तदर्श च पतन्नेव विविधद्रुमभूषितं दीपं शाखामृगाश्रेष्ठा मलयोपमवनानि च
मलयोपवनानि च सागरं सागरानूपान् सागरानूपजान् द्रुमान् सागरस्य पत्नीनां सागरस्य च पत्नीनां मुखान्यपि विलोकयत् स महामेघसङ्काशं समीक्ष्यात्मानमात्मवान् विरुन्धन्तमिव काशं चकारमतिमान् मतिम् कायवृद्धिं प्रवेगं च मम दृष्ट्वैव राक्षसाः मयि कौतूहलं कुर्युरिति मेने महामतिः ततः शरीरं संक्षिप्य तत्महीधर सन्निभं पुनः प्रकृतिमापेदे वीतमोह इवात्मवान् तद्रूप मति संक्षिप्य हनुमान् प्रकृतो स्थितः त्रीन्क्रमानिव विक्रम्य बलिर्वीर्यहरो हरिः स चारु नानाविधरूपधारी परं समासाद्य समुद्रतीरं परैरशक्यं प्रतिपन्नरूपः समीक्षितात्मा समेक्षितार्थः ततः स लब्धस्य गिरे समृद्धे विचित्रकूटे निपपातकूटे सकेतकोद्याल कोद्यालकनारिकेले महाप्रकूट प्रतिमो महात्मा ततस्तु सम्प्राप्य समुद्रतीरं समीक्ष्य लङ्कां गिरिवर्यमूर्ध्नि कायस्तु तस्मिन् निपपात पर्वते विदूय रूपं व्यतयन् मृगद्विजान् ससागरं दानवपन्नगायुतं बलेन विक्रम्य महोमिमालिनं निपत्य शतीरे च महोदधेस्तदा ददर्श लङ्काम् अपरावतीमिव इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डः सर्गः प्रथमः सर्गः सुन्दरकाण्डे प्रथमः सर्गः